Namaste. Many of you have requested to add Sanskritam script to read along the videos. Please find the transcript in Sanskritam with English translation in the description section of each video. Also, there are subtitles available in both Sanskritam and English transliteration along with English translation. Please let me know if you would like any other details to be added to help you understand the stories and study along. महाभारतम् कर्णस्य दिग्विजयः। गन्धर्वयुद्धे पराजितः दुर्योधनः कथञ्चित् स्वजीवरक्षणं कृत्वा महता अपमाननेन तप्यमानः सन् स्वजनैः सह वनात् हस्तिनापुरं प्रति प्रस्थितवान्। मार्गे एकः तटाकः लब्धः। तत्रैव शिबिरं निर्माय तात्कालिकवसतिं कृतवान् सः। युद्धे पराजयं प्राप्य पलायितवान् कर्णः अपि तत् शिबिरम् आगतवान्। सः दुर्योधनस्य श्लाघनं कृतवान्। भवान् महापराक्रमी, एकः एव भवान् गन्धर्वान् युद्धे पराजितवान्। भवादृशः शूरः विश्वे अपरः कोऽपि नास्ति इति। कर्णस्य श्लाघनस्य श्रवणात् दुर्योधनस्य दुःखम् अधिकम् अभवत्। सः युद्धे यद्यत् संवृत्तं तत् सर्वं कर्णं निवेद्य, मित्र, यदि जयः प्राप्तः स्यात् तर्हि कीर्तिः अभविष्यत्, यदि मरणं स्यात् तर्हि स्वर्गप्राप्तिः वा अभविष्यत्। किन्तु इदानीं तदुभयम् अपि न जातम्। उपहासपात्रता प्राप्ता मया। एतम् अपमानं सोढुं न शक्नोमि, अतः हस्तिनापुरं प्रति न गच्छामि। पितुः कृते मुखं दर्शयितुं मम मनः न इच्छति। युद्धविवरणं कथं वा बान्धवान् वदामि। वस्तुतः मम जीवनात् एव विरक्तिः आगता। अहम् अत्रैव प्रायोपवेशं करिष्यामि। भवन्तः सर्वे हस्तिनापुरं गत्वा दुःशासनस्य पट्टाभिषेकं कुर्वन्तु इति उक्त्वा अनुजम् आलिङ्गितवान्। कर्णः दुर्योधनस्य शोकं दृष्ट्वा कुपितः। भवान् किमर्थं शोकं करोति? एतेन इतोपि दुःखम् अधिकं भवति। मनसः शान्तिः न नश्यति। पाण्डवाः भवन्तं मोचितवन्तः इति भवान् किमर्थं चिन्तां करोति? भवतः प्रजाः ते भवदीयां सेवां कृतवन्तः, कर्तव्यं पालितवन्तः, तावदेव। अत्र अवमानस्य का प्रसक्तिः? भवान् मरणं प्राप्नोमि इति यद्वदति तद् भवतः सामन्तराजाः यदि शृण्वन्ति तर्हि ते भवन्तम् उन्मत्तं भावयन्ति। अतः दुर्योधन, एतादृशम् अविवेकपूर्णं चिन्तनं त्यजतु इति सः बोधितवान्। अनुपदमेव शकुनिः उक्तवान्, अहं द्यूतेन पाण्डवानां सर्वस्वं स्वायत्तीकृत्य भवते दत्तवान् अस्मि, परन्तु भवान् तत् सर्वं त्यक्त्वा प्रायोपवेशं करोमि इति वदति खलु? एतत् अत्यन्तम् अनुचितं कार्यम् इति। कस्यापि वचनं श्रोतुम् अनिच्छन् दुर्योधनः दर्भान् भूमौ प्रसार्य वल्कलवस्त्रं धृत्वा प्रायोपवेशार्थं सिद्धः जातः। देवताभिः पराजिताः असुराः पाताललोके वसन्ति स्म। तैः दुर्योधनस्य प्रायोपवेशदीक्षाविषयः ज्ञातः। तत्क्षणं ते तं पातालम् आनेतुम् अग्निं प्रतिष्ठाप्य अथर्ववेदमन्त्रेण यज्ञं कृतवन्तः। ततः कृत्य नामकः पुरुषः उद्भूतः। सः तान् पृष्टवान्, मया किं कर्तव्यम् इति। असुराः उक्तवन्तः, भूलोके प्रायोपवेशं कर्तुम् उद्युक्तं दुर्योधनं पाताललोकम् आनयतु इति। कृत्यः दुर्योधनं पातालं प्रति आनीतवान्। दानवाः आरात्रि दुर्योधनेन सह वार्तालापं कृतवन्तः। भवतः सामन्तराजाः बहुशूराः,
भवान् च उत्तमः क्षत्रियः। क्षत्रियधर्मं परित्यज्य भवान् प्रायोपवेशं कर्तुं किमर्थम् उद्युक्तः? एतेन आत्महत्यादोषात् ऋते अन्यत् किमपि न लभ्यते। सुखं शान्तिः कीर्तिः वा न उपलभ्यते। भवान् प्रायोपवेशं करोति चेत् भवतः शत्रवः आनन्दम् अनुभवन्ति तावदेव। ईश्वरप्रसादेन भवतः शरीरं वज्रमयम् अस्ति। लोकमातुः वरप्रसादेन वयमेव भवतः शरीरस्य सृष्टिं कृतवन्तः। भवान् सामान्यः न, साक्षात् दैवांशसम्भूतः। भवतः पक्षपातिनः सर्वे अपि अस्मदंशसम्भूताः एव। भवतः स्नेहितः कर्णः अपि नरकासुरस्य अंशेन सम्भूतः। अतः अलं चिन्तया प्रायोपवेशेन वा इति उक्त्वा तस्मिन् उत्साहं पूरयित्वा प्रेषितवन्तः। कृत्यः तं पुनः भूलोकम् आनीय यथा पूर्वं दर्भशय्यायां शाययित्वा अदृश्यः अभवत्। प्रभाते निद्रातः उत्थितः दुर्योधनः रात्रौ संवृत्तं सर्वं स्वप्नं भावितवान्। अतः आत्मना दृष्टम् अनुभूतं च कमपि न उक्तवान् सः। कर्णः पुनरपि दुर्योधनस्य सान्त्वनं कृतवान्। एतेन समाहितः दुर्योधनः परिवारजनैः सह उत्साहेन हस्तिनापुरं समागतः। सभायां भीष्मः दुर्योधनम् उद्दिश्य भवान् अस्माकं सर्वेषां वचनं तिरस्कृत्य घोषयात्रां गत्वा पराजयं प्राप्तवान्। धर्मराजः भवतः मानं संरक्ष्य भवद्विषये औदार्येण व्यवहृतवान्। कर्णस्य वचनं श्रुत्वा भवान् पाण्डवानां वैमनस्यं सम्पादितवान्। यस्मिन् भवतः विशेषमैत्री अस्ति सः कर्णः भवतः आपत्काले पलाय्य स्वप्राणान् रक्षितवान्। अतः दुर्योधन, इदानीं वा भवान् पाण्डवैः सह सन्धिं कृत्वा वंशस्य रक्षणं करोतु इति उक्तवान्। गर्वितः दुर्योधनः एतस्मिन् उपदेशे अनादरं प्रकटयन् अट्टहासं च कुर्वन् कर्ण, शकुनी, दुःशासनैः सह सभातः निर्गतः। भीष्मस्य वचनेन कर्णः नितरां खिन्नः जातः आसीत्। अतः सः दुर्योधनेन उक्तवान्, राजन्, सेनां मदधीनां करोतु। अर्जुन, भीम, नकुल सहदेवैः सम्भूय सम्पादितान् देशान् अहम् एकः एव जित्वा भवते दास्यामि। तदा सः वृद्धः भीष्मः मां लघुतया परिगणयितुम् अर्हः न भविष्यति इति। दुर्योधनः अस्तु इति वदन् अनुमतिं दत्तवान्। सेनासमेतं गतः कर्णः प्रथमं द्रुपदराजं पराजित्य उपायनं स्वीकृत्य ततः उत्तराभिमुखं गत्वा अंग, वंग, कलिंग, मगध, मत्स्य, कोसल प्रभृतीनां देशानां राज्ञः जित्वा सर्वेभ्यः अपि उपायनं प्राप्तवान्। पश्चात् सः दक्षिणे अपि जैत्रयात्रां कृत्वा अनेकान् राज्ञः जितवान्। रुक्मिणीप्रभृतयः राजानः तस्य विरोधम् अकृत्वा स्नेहेन एव उपायनादिकं दत्तवन्तः। एवं दिग्विजयं कृत्वा महत् ऐश्वर्यं सम्पाद्य कर्णः हस्तिनापुरं प्रत्यागतवान्। दुर्योधनः कर्णेन कृतं साहाय्यं कृतज्ञतापूर्वकं स्मरन् यद्यपि मम पक्षे भीष्मः, द्रोणः, बाह्लीकः इत्यादयः सन्ति, तथापि भवता यादृशं साहाय्यं कृतं तादृशं न कृतं तैः। भवत्सदृशः अन्यः नास्ति एव लोके इति श्लाघितवान्। कर्णस्य दिग्विजयस्य अनन्तरं दुर्योधनस्य मनसि भावना आगता यत् मया अपि राजसूययागः करणीयः इति। तदर्थं सः ऋत्विजः मेलयित्वा निवेदितवान् यत् सर्वविधव्यवस्थां कृत्वा भवद्भिः राजसूययागः निर्वर्तनीयः इति।
किन्तु ऋत्विजः एतं प्रस्तावं निराकुर्वन्तः यावत् पाण्डवाः भवता न जीयन्ते तावत् राजसूययागः कर्तुं न शक्यः। अन्यच्च भवतः पिता इतोपि जीवति, अतः भवान् चक्रवर्ती भवितुं न अर्हति। अतः राजसूययागस्य चिन्तनं सर्वथा मास्तु। राजसूययागसमः कश्चन अन्यः यागः अस्ति, तस्य नाम वैष्णवयागः इति। तं यागं कर्तुम् अर्हति भवान् इति सूचितवन्तः। दुर्योधनः एतत् वचनं कर्णशकुनिप्रभृतीन् अनुजान् च उक्तवान्। तदा ते उक्तवन्तः, ऋत्विजः यथा वदन्ति तथा करणम् एव उचितम् इति। ततः यज्ञस्य निमित्तं सर्वविधसन्नाहाः कृताः। राजधानीतः बहिः यज्ञशाला निर्मिता। द्वैतवने वसतां पाण्डवानां निमन्त्रणार्थं दुर्योधनः दूतं प्रेषितवान्। यागवार्तां श्रुत्वा सन्तोषं प्रकटयन् धर्मराजः, दुर्योधनः यागं करोति यत् तत् महते सन्तोषाय यज्ञकाले उपस्थातव्यम् इति ममापि महती इच्छा। किन्तु इदानीं यदि अहं हस्तिनापुरम् आगमिष्यामि तर्हि मम वनवासदीक्षायाः भङ्गः भवति। अतः अहम् आगन्तुं न शक्नोमि। भवान् एतं विषयं मद्वचनैः राजानं वदतु इति उक्तवान्। किन्तु तं दूतम् उद्दिश्य उक्तवान् भीमः, वनवासस्य अज्ञातवासस्य च अनन्तरं धर्मराजः दुर्योधनं तदनुजान् च बलिपशुत्वेन परिकल्प्य आयुधैः एकं महायज्ञं करिष्यति। तस्मिन् यज्ञे भागं ग्रहीतुं वयं सर्वे आगमिष्यामः। मद्वचनैः भवान् एतं सन्देशं दुर्योधनं वदतु इति। दुर्योधनस्य वैष्णवयागः निर्विघ्नं यथाविधि परिसमाप्तः। कर्णः दुर्योधनम् अभिनन्दनवचनानि वदन्, अग्रिमे युद्धे पाण्डवान् जित्वा भवद्द्वारा राजसूययागम् एव कारयिष्यामि इति उक्तवान्। पाण्डवाः द्वैतवने दीर्घकालं यावत् स्थितवन्तः आसन्। अतः तत्र मृगाणां संख्या न्यूना जाता। तत्कारणतः धर्मराजः अनुजैः सह पुनरपि काम्यकवनं गतवान्। तत्र ते फलमूलकन्दशाकादिभिः उदरं पूरयन्तः दिनानि यापितवन्तः। एवम् 11 वर्षात्मकः वनवासः समाप्तः। धर्मराजस्य मनः अशान्तम् आसीत्। यदि अहं द्यूते मतिं न कृतवान् स्याम् तर्हि मम अनुजैः द्रौपद्या च एतादृशं कष्टम् अनुभोक्तव्यं न अभविष्यत्। अग्रिमदिनानि स्मरामि चेत् शरीरं भीत्या कम्पते। पाण्डवान् सर्वान् मारयिष्यामि इति दुर्योधनाय वचनं दत्तवान् अस्ति कर्णः। अतः अस्माभिः सर्वैः घोरयुद्धे भागः गृहीतव्यः भवेत् इत्येवं बहुधा चिन्तयन् धर्मराजः रात्रौ अपि निद्रां न प्राप्नोति स्म। पाण्डवाः यदा काम्यकवने आसन् तदा कदाचित् व्यासः तत्र आगतवान्। पाण्डवानां दुःस्थितिं दृष्ट्वा सः नितरां खिन्नः जातः। सः पाण्डवान् उत्साहवर्धकानि वचनानि उक्त्वा 13 वर्षात्मकं वनवासं यथा नियमं समाप्य भवन्तः पुनरपि राज्यं प्राप्स्यन्ति एव इति उक्त्वा आशिषा अनुगृह्य ततः निर्गतवान्। एवं पाण्डवाः अरण्ये सञ्चरन्तः यदा कष्टम् अनुभवन्तः आसन् तदा दुर्योधन कर्ण शकुनिप्रभृतयः चिन्तयन्तः आसन् यत् किं कृतं चेत् पाण्डवाः कष्टगर्ते पतेयुः इति। एतस्मिन् एव अवसरे महर्षिः दूर्वासाः 10,000 शिष्यैः सह हस्तिनापुरम् आगतवान्। दूर्वासाः महाकोपशीलः। अतिथिसत्कारे अल्पः लोपः भवति चेदपि कुपितः भवति स्म सः।
शापम् अपि ददाति स्म। अतः दुर्योधनः तदनुजाः च दूर्वाससः सत्कारविषये विशेषास्थां प्रदर्शयन्तः भक्त्या श्रद्धया च तस्य सेवां कुर्वन्तः विनयेन नम्रतया च व्यवहृतवन्तः। दूर्वासाः बहुधा दुर्योधनस्य परीक्षां करोति स्म। राजन्, वयं नितरां बुभुक्षिताः स्मः। शीघ्रं भोजनव्यवस्थां कारयतु, वयं स्नानं कृत्वा आगमिष्यामः इति उक्त्वा नदीं गतः सः दीर्घकालस्य अनन्तरं प्रत्यागत्य बुभुक्षा नास्ति अस्माकम् इति वदति स्म। कदाचित् मध्यरात्रे उत्थाय वयं बुभुक्षिताः स्मः इति वदति स्म। भोजनं परिविष्टं चेत् बुभुक्षा नास्ति इति वदति स्म। पुनः कदाचित् हन्त कीदृशं भोजनम् एतत् इति उक्त्वा भोजनं मध्ये एव परित्यज्य उत्थाय गच्छति स्म। एवं बहुधा पीड्यमानः अपि दुर्योधनः सहनया व्यवहरन् दुर्वाससः सेवां कृतवान्। तस्मात् सन्तुष्टः दुर्वासाः, राजन्, भवतः परिचर्यया अहं सन्तुष्टः अस्मि, अपेक्षितं वरं याचयतु भवान् इति उक्तवान्। दूर्वासाः असन्तुष्टः सन् शापं न दत्तवान् यत् ततः नितरां सन्तुष्टः दुर्योधनः शकुनी कर्ण दुःशासनादिभिः समालोच्य दूर्वाससम् उद्दिश्य, श्रीमन्, परं सात्विकः धर्मराजः अरण्ये अस्ति। तेन सह तदीयाः सहोदराः, पत्नी, अनेके ब्राह्मणाः च सन्ति। तेभ्यः सर्वेभ्यः भोजनं दत्त्वा स्वयं च भुक्त्वा द्रौपदी यदा शयनं करिष्यति तदा भवता तत्र गत्वा आतिथ्यम् अभ्यर्थनीयम्। एषः एव मया याच्यमानः वरः इति उक्तवान्। एतत् अङ्गीकृत्य दूर्वासाः शिष्यैः सह ततः प्रस्थाय काम्यकवनं प्राप्तवान्। एतत् ज्ञातवतः दुर्योधनस्य सन्तोषस्य पारः एव न आसीत्। पाण्डवाः दूर्वाससः कोपस्य पात्रीभूताः सन्तः तदीयं शापं प्राप्य विनाशं प्राप्स्यन्ति, तदा अस्माकम् अभिलाषा पूरिता भविष्यति इति दुर्योधनम् उक्तवान् कर्णः। एतत् श्रुत्वा शकुनी दुःशासनादयः अपि सन्तुष्टाः। काम्यकवने कदाचित् द्रौपदी पतीनां ब्राह्मणानां च भोजनस्य अनन्तरं स्वयम् अपि भुक्त्वा शयनं कृतवती आसीत्। तत्समये महर्षिः दूर्वासाः 10,000 शिष्यैः सह तत्र आगतवान्। धर्मराजः अनुजैः सह गत्वा तान् सर्वान् आदरेण स्वागतीकृतवान्। अर्घ्यपाद्यादिभिः सत्कृत्य, महात्मन्, सशिष्यः भवान् अस्माकम् आतिथ्यं स्वीकुर्यात् इति निवेदितवान्। घोरारण्ये वसन् एषः धर्मराजः 10,000 शिष्यैः युक्तस्य मम सत्कारं कर्तुं शक्नुयात् वा न वा इत्यपि अचिन्तयन् दूर्वासाः धर्मराजस्य आतिथ्यस्वीकारप्रस्तावं सहर्षम् अङ्गीकृत्य स्नानार्थं शिष्यैः सह गङ्गानदीं गतवान्। एतावतां जनानां कृते कथं वा भोजनव्यवस्था करणीया इति समस्यां प्राप्तवती द्रौपदी। बहुधा चिन्तनानन्तरम् अपि मार्गान्तरम् अपश्यन्ती सा कृष्णं भक्त्या स्मृतवती अनुवर्तते।